बोल शंकर भगवान की जय। ओम नमः संभवाय च मयोभवाय च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च शिवाय नमः। ओम श्री हरि श्री गणेशाय नमः। हरि ओम गणानान्त्वा गणपति गंहवामहि प्रियाणान्त्वा प्रियपति गंहवामहि निधीनान्त्वा निधिपति गंहवामहि वसु मम आहम जानि गर्भधमा त्वम जासि गर्भधम मैं गायत्री तिष्ठुप जगत्यानुष्ठुप पंक्त्या सह बृहतुष्णिहा ककुप्सूचिभिः साम्यन्तु त्वा द्विपदा जा चतुष्पदा स्त्रिपदा जा च खट्पदाः विछन्दा जा च सच्छन्दाः सूचिभिः साम्यन्तु त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारिखयः सप्तदिव्याः पूर्वीकां पन्थामनुदृश्य धीरा अन्वाले भिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तशतथैवैति दूरङ्गमञ्ज्योतिखाञ्ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु जेन कर्माण्यपसो मणिखिणो जग्नेन कृण्वन्ति विदधि कुधीराः यदपूर्वं यक्षवन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रजानमुत चेतो दृष्टिश्च ज्योतिरन्तरमृतं प्रजास् यस्मानरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन जग्नस्थायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् निचः श्यामयजुगुंखि यस्मिन् परिस्थितारथनाभाविवाराः यस्मिन् चितगं सर्वभूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिवजन् मनुख्यान्ने नीयतेभिः सुभिर्वा चिन इव हत्प्रतिष्ठं जदजिरञ्जविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु